नमो भगवते वासुदेवाय। अथ चतुर्थोऽध्यायः। ऋषय ऊचुः साधुसूतचिरञ्जीव चिरमेवं प्रसादिनः श्रीभागवतमाहात्म्यमपूर्वं त्वन्मुखाच्छ्रुतं तत्स्वरूपं प्रमाणं च विधिं च श्रवणे वद। तद्वक्तुर्लक्षणं सूत श्रोतुश्चापि वदाधुना। सूत उवाच श्रीमद्भागवतस्याथ श्रीमद्भगवतः सदा स्वरूपमेकमेवास्ति सच्चिदानन्दलक्षणम् श्रीकृष्णासक्तभक्तानां तन्माधुर्यप्रकाशकम् समुज्जृम्भति यद्वाक्यं विद्धि भागवतं हि तत्। ज्ञानविज्ञानभक्त्यङ्ग चतुष्टयपरं वचः मायामर्दनदक्षं च विद्धि भागवतं च तत्। प्रमाणं तस्य को वेद ह्यनन्तस्याक्षरात्मनः ब्रह्मणे हरिणा तद्दिक् चतुः श्लोक्या प्रदर्शिता तदानन्त्यावगाहेन स्वेप्सिता वहनक्षमाः। त एव सन्ति भो विप्रा ब्रह्मविष्णुशिवादयः मितबुद्ध्यादिवृत्तीनां मनुष्याणां हिताय च। परीक्षिच्छुकसंवादो योऽसौ व्यासेन कीर्तितः ग्रन्थोऽष्टादशसाहस्रो योऽसौ भागवताभिधः। कलिग्राहगृहीतानां स एव परमाश्रयः श्रोतारोऽथ निरूप्यन्ते श्रीमद्विष्णुकथाश्रयाः। प्रवरा अवराश्चेति श्रोतारो द्विविधा मताः। प्रवराश्चातको हंसः शुको मीनादयस्तथा। अवरा वृकभूरुण्ड वृषोष्ट्राद्याः प्रकीर्तिताः। अखिलोपेक्षया यस्तु कृष्णशास्त्रश्रुतौ व्रती स चातको यथाम्भोद मुक्ते पाथसि चातकः। हंसः स्यात् सारमादत्ते यः श्रोता विविधाच्छ्रुतात् दुग्धेनैक्यं गतात् तोयाद् यथा हंसो मलम्पयः। शुकः सुष्ठुमितं वक्ति व्यासं श्रोत्रींश्च हर्षयन् सुपाठितः शुको यद्वत् शिक्षकं पार्श्वगानपि शब्दं नानिमिषो जातु करोत्यास्वादयन् रसम्। श्रोता स्निग्धो भवेन्मीनो मीनः क्षीरनिधौ यथा यस्तुदन् रसिकान् श्रोत्रीन् विरौत्यज्ञो वृको हि सः। वेणुस्वनरसासक्तान् वृकोरण्ये मृगान् यथा भूरुण्डः शिक्षयेदन्यान् श्रुत्वा न स्वयमाचरेत्। यथा हिमवतः शृङ्गे भूरुण्डाख्यो विहङ्गमः सर्वं श्रुतमुपादत्ते सारासारान्धधीर्वृषः। स्वादुद्राक्ष्यां खलिं चापि निर्विशेषं यथा वृषः। स उष्ट्रो मधुरं मुञ्चन् विपरीते रमेतयः यथा निम्बं चरत्युष्ट्रो हित्वाम्रमपि तद्युतम्। अन्येऽपि बहवो भेदा द्वयोर्भृङ्गखगादयः विज्ञेयास्तत्तदाचारैस्तत्तत्प्रकृतिसम्भवैः। यः स्थित्वाभिमुखं प्रणम्य विधिवत् त्यक्तान्यवादो हरेर्लीलाः श्रोतुमभीप्सतेति निपुणो नम्रोऽथ क्लिप्ताञ्जलिः। शिष्यो विश्वसितो नुचिन्तनपरः
प्रश्नेऽनुरक्तः शुचिर् नित्यं कृष्णजनप्रियो निगदितः श्रोता स वै वक्तृभिः भगवन्मतिरनपेक्षः सुहृदो दीनेषु सानुकम्पो यः बहुधा बोधनचतुरो वक्ता सम्मानितो मुनिभिः अथ भारतभूस्थाने श्रीभागवतसेवने विधिं शृणुत भो विप्रा येन स्यात् सुखसन्ततिः राजसं सात्विकं चापि तामसं निर्गुणं तथा चतुर्विधं तु विज्ञेयं श्रीभागवतसेवनं सप्ताहं यज्ञवद् यत्तु सश्रमं सत्वरं मुदा सेवितं राजसं तत्तु बहुपूजादिशोभनं मासेन ऋतुना वापि श्रवणं स्वादसंयुतं सात्विकं यदनायासं समस्तानन्दवर्धनं तामसं यत्तु वर्षेण सालसं श्रद्धया युतं विस्मृतिस्मृतिसंयुक्तं सेवनं तच्च सौख्यदं वर्षमासादिनानां तु विमुच्य नियमाग्रहं सर्वदा प्रेमभक्त्यैव सेवनं निर्गुणं मतम् पारीक्षितेऽपि संवादे निर्गुणं तत्प्रकीर्तितं तत्र सप्तदिनाख्यानं तदायुर्दिनसंख्यया अन्यत्र त्रिगुणं चापि निर्गुणं च यथेच्छया यथा कथञ्चित् कर्तव्यं सेवनं भगवच्छ्रुतेः ये श्रीकृष्णविहारैकभजनास्वादलोलुपाः मुक्तावपि निराकाङ्क्षास्तेषां भागवतं धनं येऽपि संसारसन्तापनिर्विण्णा मोक्षकाङ्क्षिणः तेषां भवौषधं चैतत् कलौ सेव्यं प्रयत्नतः ये चापि विषया रामाः सांसारिकसुखस्पृहाः तेषां तु कर्ममार्गेण या सिद्धिः साधुना कलौ सामर्थ्यधनविज्ञान भावादत्यन्तदुर्लभा तस्मात् तैरपि संसेव्या श्रीमद्भागवती कथा धनं पुत्रांस्तथा दारान् वाहनादि यशो गृहान् असापत्न्यं च राज्यं च दद्याद् भागवती कथा इह लोके वरान् भुक्त्वा भोगान् वै मनसेप्सितान् श्रीभागवतसङ्गेन यात्यन्ते श्रीहरेः पदम् यत्र भागवती वार्ता ये च तच्छ्रवणे रताः तेषां संसेवनं कुर्यात् देहेन च धनेन च तदनुग्रहतोऽस्यापि श्रीभागवतसेवनं श्रीकृष्णव्यतिरिक्तं यत् तत्सर्वं धनसङ्गितं कृष्णार्थीति धनार्थीति श्रोता वक्ता द्विधा मतः यथा वक्ता तथा श्रोता तत्र सौख्यं विवर्धते उभयोर्वैपरीत्ये तु रसाभासे फलच्युतिः किन्तु कृष्णार्थिनां सिद्धिर्विलम्बेनापि जायते धनार्थिनस्तु संसिद्धिर्विधिसम्पूर्णतावसात् कृष्णार्थिनो गुणस्यापि प्रेमैव विधिरुत्तमः आसमाप्तिसकामेन कर्तव्यो हि विधिः स्वयं स्नातो नित्यक्रियां कृत्वा प्राश्यपादोदकं हरेः पुस्तकं च गुरुं चैव पूजयित्वोपचारतः ब्रूयाद् वा शृणुयाद् वापि श्रीमद्भागवतं मुदा पयसा वा हविष्येण मौनं भोजनमाचरेत् ब्रह्मचर्यमधः सुप्तिं क्रोधलोभादिवर्जनं
कथान्ते कीर्तनं नित्यं समाप्तौ जागरं चरेत् ब्राह्मणान् भोजयित्वा तु दक्षिणाभिः प्रतोषयेत् गुरवे वस्त्रभूषादि दत्त्वा गां च समर्पयेत् एवं कृते विधाने तु लभते वाञ्छितं फलम् दारागारसुतान् राज्यं धनादि च यदीप्सितं परं तु शोभते नात्र सकामत्वं विडम्बनं कृष्णप्राप्तिकरं शश्वत् प्रेमानन्दफलप्रदम् श्रीमद्भागवतं शास्त्रं कलौकीरेण भाषितम् श्रीस्कान्दे महापुराण एकाशीतिसाहस्र्यां संहितायां द्वितीये वैष्णवखण्डे श्रीमद्भागवतमाहात्म्ये भागवतश्रोतृवक्तृलक्षणश्रवणविधिनिरूपणं नाम चतुर्थोऽध्यायः।